विशाला कल्याणी स्फुटरुचिरयोध्या कुवलैः कृपाधाराधारा किमपि मधुरा भोगवतिका। अवन्ती दृष्टिस्ते बहुनगरविस्तारविजय ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तबकमकरन्द्यै मकरन्द्यैकरसिकं कटाक्षवाक्ये व्याक्षेपभ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरस स्वादतरलौ असूया संसर्गात् अलिकलनयनं किञ्चिदरुणं शिवे शृङ्गारार्ध तदितरजने कुत्सनपरासरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजैनी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणागते कर्णाभ्यर्णं गरुत इव पक्ष्माणि दधति पुरां भेत्सुचित्तप्रशमरस विद्रावणफले इमे नेत्रे गोत्राधरपतिकुले कुलोत्तंस कलिके तव कर्णाकृष्टस्मरजरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रत्रितयमिदमीशानदयिते पुनः पुनः स्रष्टुं देवान् द्रुहिण हरिरुद्रानुपरतान् रजः सत्वं बिभ्रत् तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीन हृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः नदः शोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि सम्भेद मनघं निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणि धरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतं निमेषास्तव दृशः तवापर्णे कर्णे जपनयन शून्यचकिता निलीयन्ते तो ये नियतमनिमेषाः शफरिकाः इयं च श्रीर्बद्धच्छद पुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च निघटय्य प्रविशति। दृशाद्राग्भीयस्याधरदलितनीलोत्तलरुचा दवीयांसं दीनं स्नपय कृपया मामपि शिवे। अनेनायं धन्यो भवति न च ते हानिरियता वने वा हर्म्ये वा समकरनिपातो हिमकरः। अरालं ते पालीयुगल मगराजन्यतनयेन केशामाधत्ते कुसुमशरकोदण्डकुतुकं शिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन्नपाङ्गव्यासङ्गो दिशति शरसन्धानधिषणां स्फुरद्गण्डाभोगप्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्यदृश्यत्य वनिरथमर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते। सरस्वत्याः सूक्तिः अमृतलहरी कौशलहरीः पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्यामविरलम्। चमत्कारश्लाघाचलितशिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते। असौ नासावंशः तु हिमगिरिवंशध्वजपटि त्वदीयो नेदीयः फलतु फलमस्माकमुचितं वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितं समृद्ध्या यत्तासां बहिरपि च मुक्तामणिधरः प्रकृत्या रक्तायाः तव सुदति दन्तच्च।